सुवर्णवर्णो भुजगोपवीतीनादान्तको निष्कुरः सुवर्णः प्रह्लादवद्भागवताग्रगण्यध्वजेश्वरो नः शुभमातनोतु। शक्र उवाच शाकम्भर्यास्तु कवचम् सर्वरक्षाकरं नृणाम् यन्न कस्यचिदाख्यातम् तन्मे कथय षण्मुख। स्कन्द उवाच शक्रशाकम्भरी देव्याः कवचम् सिद्धिदायकम् कथयामि महाभाग शृणु सर्वशुभावहम्। अस्य श्रीशाकम्भरी कवचस्य स्कन्द ऋषिः शाकम्भरी देवता अनुष्टुप् छन्दः चतुर्विध पुरुषार्थ सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शूलं खड्गं च डमरुं दधानामभयप्रदाम् सिंहासनस्थां ध्यायामि देवीं शाकम्भरीमहम्। शाकम्भरी शिरः पातु नेत्रे मे रक्तदन्तिका कर्णौ मे नन्दजः पातु नासिकां पातु पार्वती। कोष्ठौ पातु महाकाली महालक्ष्मीश्च मे मुखम् महासरस्वती जिह्वां चामुण्डावतु मे रदाम्। कालकण्ठसती कण्ठम् भद्रकाली करद्वयम् हृदयं पातु कौमारी कुक्षिं मे पातु वैष्णवी। नाभिं मेऽवतु वाराही ब्राह्मी पार्श्वे ममावतु पृष्ठं मे नारसिंही च योगीशा पातु मे कटिं। ऊरु मे पातु वामोरुः जानुनी जगदम्बिका जङ्घे मे चण्डिका पातु पादौ मे पातु शाम्भवी। शिरः प्रभृतिपादान्तं पातु पातु मां सर्वमङ्गला। रात्रौ पातु दिवा पातु त्रिसन्ध्यं पातु मां शिवा। गच्छन्तं पातु तिष्ठन्तं शयानं पातु शूलिनी। राजद्वारे च कान्तारे खड्गिनी पातु मां पथि। सङ्ग्रामे सङ्कटे वादे नद्युत्तारे महावने ब्राह्मणेनात्मशूलस्य पातु मां परमेश्वरी। गृहं पातु कुटुम्बं मे पशुक्षेत्रधनादिकं योगक्षेमं च सततं पातु मे वनशङ्करी। इतीदं कवचं पुण्यं शाकम्भर्याः प्रकीर्तितं यस्त्रिसन्ध्यं पठेच्छक्र सर्वापद्भिः समुच्यते। तुष्टिं पुष्टिं तथारोग्यं सन्ततिं सम्पदं च शम् शत्रुक्षयं समाप्नोति कवचस्यास्य पाठतः। शाकिनी डाकिनी भूत बालग्रह महाग्रहाः नश्यन्ति दर्शनात्रस्ताः कवचं यः पठतस्त्विदम् सर्वत्र जयमवाप्नोति धनलाभं च पुष्कलम्। विद्यां वाक्पटुत्वां चापि शाकम्भर्याः प्रसादतः। आवर्तनसहस्रेण कवचस्यास्य वासव यद्यत् कामयते भीष्टम् तत्सर्वं प्राप्नुयात् ध्रुवम्। इति श्रीस्कन्दपुराणे
स्कन्दप्रोक्तम् शाकम्भरी कवचम्।